स्कंदः अथ दशमोऽध्यायः 10th chapter संश्लोका 1 मैत्रेय उवाच प्रजापतेर्दुहितरम् शिशुमारस्य वै ध्रुवः स्वयेमे भ्रमिन्नाम तत्सुतौ कल्पवत्सरौ इलायामपि भार्यायां वायो पुत्र्या महाबलः पुत्रम् उत्कलनामानम् योषिद्रक्तमजीजनत् पुत्रम् उत्कलनामानम् योषित् रत्नम् अजीजनत् उत्तमस्वत्कृतोद्बाहो हृदयायां बलीयसा अतः पुण्यजनेनाद्रौ तन्मातास्य गतिं गता ध्रुवो भ्रातृवधं श्रुत्वा कोपामर्षसु चार्पितः जैत्रं स्यन्दनमास्थाय ततः पुण्यजनालयम् गत्वा उदीचीन्दुषं राजा रुद्रानुचरसेविता ददर्श इव वद्रोण्याम् गुह्यकसङ्कुलाम् दद्मौ शङ्खं बृहद्बाहुः दिशश्चानुनादयन् येनोद्विग्नदृशक्षब्दः उपदेव्योऽत्र सन्दृशम्
विघ्न दृशस्तप्तः ततो निष्क्रम्य बल मुल्ल सोल्लुंगो ततो निष्क्रम्य बलिन देव महाभटाः असहन्तस्तन्निनादम् अभिपेतुरुदायुधाः तथा नापततो वीर उग्रधन्वा महारथः एकैकं युगपत् सर्वान् अहन्दाने त्रिभिस्त्रिभिः देवैललाटलग्नैस्तैः विशुभिः सर्व एव हि मत्वा निरस्तमात्मानम् आशंसन् कर्म तस्य तत् तेऽपि चामुममृष्यन्तः पादस्पर्श विमोरगाः शरीरविध्यन् युगपत् द्विगुणं प्रचिकीर्षवः ततः परिगनिस्त्रिंशैः रासशूलपरश्वदैः शक्तिरिष्टिभिः विशुण्डिभिः चित्रवाजैशरैरपि शक्तिरिष्टिभिर्भृशुण्डिभिः चित्रवाजैशरैरपि अभ्यवर्षन् प्रकुपिताः सरतं सहसारथिम् सन्तः तत्प्रतीकर्तुम्
अयुतानि त्रयोदश औतानपादिस्तदा शस्त्रवर्षेण भूरिणा न उपादृश्य तच्छन्न आसारेण यथा गिरिः सिद्धानां दिवि पश्यता अतोऽयं मानवः सूर्यः अग्रः पुण्यजनार्णवे नदस्तु यातु दानेषु जयकाशिष्वथो मृते रथस्तस्य निहारादिव भास्करः धनुर्विस्फूर्जयन् दिव्यम् विशतां खेदमुद्वहन् अस्त्रौघं यदमद्वाणैः घनानीकमिवारिणः ते शापनिर्मुक्ता हित्वा वर्णानि रक्षसा कायानाभिविशुस्तिग्मा तेन शनयो यथा हल्लै संच्छिद्यमान पुरोभिश्चारुकुण्डलैः ऊरुभिर्हेमतालाभिः दोर्भिर्वय वलयवल्गुभिः शिरादित्यारकुण्डले
श्रीशैस्तमहाधनैः आश्रितास्तारणभुवः यजुर्वीरमनोहराः अतावशिष्टा इतरेरणादिरात् रक्षोगणा क्षत्रियवर्यसायकैः त्रायो विवृक्णावयवा विदुद्रुमुः मृगेन्द्र विक्रीडित ऊतपायिव अपश्यमानस्य गदाततायिनम् महामृदे कञ्चन मानवोत्तमः दृक्षन् अपि नाविशद्विषाम् नमायिना वेद चिकीर्षितं जनः इति ब्रुवन् चित्ररथस्य सारथिम् यत्तः परेषां प्रतियोगशङ्कितः शुश्रावशब्दं जलधेरिवेरितम् नभस्मतो दिक्षुरजुण्डिष्यत् तनेनाच्छादितं व्योम गणानीकेन सर्वतः विस्फुरत्तडिता दिक्षु रासयत्तनयित्तुना वृषोरुदिरौघास्त्रिक् उत्तमेदसः गगणारस्य प्रबन्धानग्रतो नघ Thank you.
रखे दृश्यत गिरिः विपेतुः सर्वतो दिशम् गदा परिगनिस्त्रिंशम् कला साश्ववर्षिणः कदा परिगनिस्त्रिंश अहयोशनि निश्वास अमन्तोऽग्निन्दुसाक्षिभिः उद्यदावन् गजामच्चाः सिंहव्याघ्राश्च यूतशः समुद्र ऊर्ध्वभिर्भीमः प्लावयन् सर्वतो भुवम् आससाद महाघ्रादः दीपान्त इव भीषणः एवं विधान्यनेकानि प्रार्थनान्यमनस्विनाम् तिक्मगतया आसुर्या मायया सुराः प्रयुक्ता मसुरैः सामायाम् अतिदुस्तरा उशाम्य तस्य मुनयः समाशंसन् समागताः मुनय ऊचुः औतानपादे भगवान् तव शार्ङ्गधन्वा हे दक्षिणोद्यवनचार्तिहरो विपक्षान् यन्नामधेयमभिधाय निशम्य श्रद्धा लोकोञ्जसा तरति